सदाशिवसमारंभां शंकराचार्यमध्यमां अस्मदाचार्यपर्यन्तां वंदे गुरुपरंपरां श्रुतिस्मृतिपुराणानां आलयं करुणालयं नमामि भगवत्पादशंकरं लोकशंकरं मूकपंचशती पादारविंद शतकं महिम्नः पन्तानं मदनपरिपन्ति प्रणयिनी प्रभुर्निर्नेतुं ते भवति यतमानोऽपि कथमः तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसः विपाकस्त्वत्पाद स्तुतिविदिषु जल्पा कयति मां गलग्राही पौरन्दरपुरवणि पल्लवरुचां धृतप्रातं यानाम् अरुणमहसाम् आदिमगुरुः समिन्दे बन्दूक स्तबकसहयुद्वादिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमा मरालीनां याणाभ्यसनकलना मूलगुरवे दरिद्राणां त्राण व्यतिकरसुरो ध्यानतरवे तमस्काण्ड प्रौढी प्रकटन तिरस्कार पटवे जनोयं कामाक्ष्याः चरणनलिनाय स्पृहयते वहन्ति सैन्दूरीं सरणिमवनम्र अमरपुरी पुरन्द्री सीमन्ते कविकमलबालार्क सुषमा त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते प्रणम्री भूतस्य प्रणयकलहत्रस्तमनसः स्मराराश्चूडावियति गृहमेदी हिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम् ययोः पीटायन्ते विबुधमुकुटीनां पटलिका ययोः सौदायन्ते स्वयमुदयबाजो बणितयः ययोः दासायन्ते सरसिजब वाद्याश्चरणयोः तयोर्मे कामाक्ष्या दिनमनुवरी वर्तु हृदयं नयन्ति संकोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्ध कचिता कवीन्द्राणां हृत्कैरव विकसनोद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरम् पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलह प्ररोकं कामाक्ष्याः चरणयुगली सा विजयते
सुपर्वस्त्रीलोलालक परिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यम्बोभिः विसृमरमरन्दैः सरसिजैः विदत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैक शरणम् अलभ्यं मन्दानां दददपि सदा मन्दगतितां विदत्ते कामाक्ष्याः चरणयुगमाश्चर्यलहरी जटाला माञ्जीर स्फुरदरुणरत्नांशुनिकरैः निषीदन्ति मध्ये न करुचिजरी गाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां दत्ते तव चरणपातोज युगली तुलाकोटिद्वन्द्व क्वणितबणिता भीतिवचसः विनम्रं कामाक्षी विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्द्री चरणयोः भवानि द्रुह्येतां भवनि बिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दु स्फुरणधरणात् दूर्जटिजटा कुटीराशोणाङ्कं वहति वपुरेणाङ्क कलिका पवित्री कुर्युर्नुः पदतलभुवः पाटलरुचः परागास्ते पाप प्रशमनदुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशा बलन्तो व्यातन्वन्ति अहमहमिकां माधवमुखाः बलाकामालाभिः न करुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्दूकसुहृदः तटिल्ले कायन्ते तव चरणपादोज किरणाः सराग सद्वेष प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धान मदिकं कतङ्कारं मातः कथय पद पद्मस्तव सतां नतानां कामाक्षी प्रकटयति कैवल्य सरणिं जपालक्ष्मीशोणः जनितपरमज्ञाननलिनी विकासव्यासङ्गः विपलितजगज्जाड्य गरिमा मनः पूर्वाद्रिं मे
तिलकयतु कामाक्षि तरसा तमस्कांडद्रोही तव चरणपातोज रमणः नमस्कुर्म प्रेंकन मणिकटक नीलोत्पलमहः पयोदौरिंकद्भिः नखकिरणपेणैर्दवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वाणलशिका वितर्कं कामाक्ष्याः सततमरुणिम्नि चरणयोः शिवे पाशायेता मलगुणितमः कूपकुहरे दिनादीशायेतां मम हृदयपातोज विपिने नभो मासायेतां सरसकविता रीतिसरिते त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निशक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ता श्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणं नमस्यासं सज्जन् नमुचि परिपन्ति प्रणयिनी निसर्ग प्रेङ्कोलत् कुरलकुलकालाहि शबले न कच्छाया दुग्धो दधिपयसिते वैद्रुमरुचा प्रचारं कामाक्षि प्रचुरयति पादाब्ज शुषमा कदा दूरी कर्तुं कटुदुरितकाकोलजनितं महान्तं संतापं मदन परिपन्ति प्रियतमे क्षणाते कामाक्षि त्रिभुवन परितापहरणे पटीयां संलप्स्ये पदकमलसेवा मृतरसं ययो सांध्यं रोचिः सततमरुणिं निःस्पृहयति ययोश्चांद्री कांतिः परिपतति दृष्ट्वा न करुचिं ययो पाकोद्रेकं पिपटिशति भक्त्या किसलयं मृदिं नः कामाक्ष्या मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलदिशनैः शास्त्रसरणौ गवेश्यं कामाक्षि ध्रुवमकृतकाणां गिरिसुते गिरामैदं पर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्रम् अमृतसरसि कामाक्षि नितरां ददानं वैषद्यं कलितरसमानन्द सुदया अलंकारं भूमेः मुनिजनमनश्चिन्मयमहा पयोदेहे अन्तस्तं तव चरणरत्नं मृगयते मनोगेहे मोहोद् भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्
तां कामाक्षी प्रसृमरतमो वञ्चनचनः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतो वन् नकररुचि सम्पर्कि विबुध स्रवन्ति श्रोतोवत् पटुमुकरितं हंसकरवैः दिनारम्भ श्रीवन् नियतमरुणच्छायसुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहाराद्रेः अधिकमनुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशा अदृश्यं कामाक्षी प्रकटयति ते पादयुगलम् पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसभमभिभूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनाना द्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैक शरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनम् पयोजं कामाक्ष्याः परिहसति पादाब्ज युगली सुराणाम् आनन्द प्रबलनतया मण्डनतया न केन्दुज्योत्स्नाभिः विसृमरतमः खण्डनतया पयोजश्रीद्वेषः व्रतरततया त्वच्चरणयोः विलासः कामाक्षी प्रकटयति नैषा करदशाम् स्थितिं न कान्तीनां न करजनुषां पादनलिन चवीनां शोणिं न तव जननि कामाक्षि नमने लभन्ति मन्दार ग्रथित नवबन्दूककुसुम स्रजां सामीचीन्यं सुरपरपुरन्द्री कचबराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसा वहन्नब्जं चक्रं धरमपि चलेकात्मकतया श्रितो मात्स्यं रूपं श्रियमपि ददानो निरुपमा त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नक श्रीसन्नद्ध स्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सतां गम्य शङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये वषट् कुर्वन्माञ्जीरज कलकलैः कर्मलहरी हवींषि प्रौदण्डं ज्वलति परम ज्ञानदहने महीयान् कामाक्षी स्फुटमहसि जोहोति सुधिया मनोवेद्यां मातः तव चरणयज्वा गिरिसुते
महामंत्रं किंचिन् मणिकटकनादैर्मृदु जपन् क्षिपन् दिक्षु स्वच्छं नकरुचिमयं वास्मनरजः नतानां कामाक्षी प्रकृतिपटुरुच्चाट्यममता पिशाचीं पादोयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति सितेन्ना चाद्यांगं न करुचिपटे नांग्रियुगली पुरंद्रीते मातः स्वयमभिसरत्येव हृदयं दिनारंभ संपन् नलिन विपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोष कामाक्षी प्रकट परमज्ञान शशिनः चकास्ति त्वत्पाद स्मरण महिमा शैलतनये धृतच्छायं नित्यं सरसिरुह मैत्री परिचितं निदानं दीप्तीनां निखिल जगतां बोधजनकम् मुमुक्षूणां मार्ग प्रतनपटु कामाक्षि पदवी पदं ते पादंगी परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम्बुदिम् अत समारोढु मनसः क्रमात् कैवल्याख्यं सुकृति सुलभां सौदवलभीं लभन्ते निःश्रेणीं इव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमतनसीमन्ति निजनाः प्रचण्डार्तिक्षोभ प्रमतनकृते प्रातिबसरी प्रवाह प्रोद्दंडी करणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याय स्पृहयति जनोयं जननिते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्रान् शुषमा गुणोत्कर्षान् माञ्जीरज कलकलैः तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्ज युगली जगद्रक्षा दक्षा जलजरुचि शिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीला लोला श्रुतिषु सुरपालादिमुकुटी तटी सीमादामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैक निपुणौ न केस्मेरौ सारौ निगमवचसां खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन्यावकमयं निरस्यन् कामाक्षी प्रणमनजुषां पङ्कमखिलम्
तुला कोटि द्वंदम दददपि च गच्छन्न तुलता गिरां मार्गं पादः गिरिवरसुते लंगयति ते प्रवालं सव्रीलं विपिन विवरे वेपयति या स्फुरल्लीलं बालातपं अधिक बालं वदति या रुचिं सांध्यां वंद्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिन पाटल्य लहरी किरंज्योत्स्ना रीतिं नकमुकरुचा हंसमनसा वितन्वाणः प्रीतिं विकचतरुणां बोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूड प्रियतमे नकांकूरस्मेर द्युतिविमल गंगांबसि सुखं कृतस्नानं ज्ञानामृतं अमलमास्वाद्य नियतं उदञ्चन्मञ्जीर स्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरतां भवां बोधौ नौकां जडिमविपिने पावकशिका प्रणम्येन्द्रादीनां अधिमुकुटमुत्तं स कलिकां जगत्तापे ज्योत्स्नां अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगलीं परात्मप्राकाश्य प्रतिपलनचुञ्चु प्रणमतां मनोज्ञस्त्वत्पादः मणिमुकुरमुद्रां कलयते यदीयां कामाक्षी प्रकृतिमसृणा शोधकदशां विदातुं चेष्टन्ते बलरिपुवदूटी कचबराः अविश्रान्तं तिष्ठन् अकृतकवच कन्दरपुटी कुटीरान्तः प्रौढं नकरुचि सटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीर वपतिः पुरस्तात् कामाक्षी प्रचुररसमाकण्डलपुरी पुरन्द्रीनां लास्यं तव ललितमालोक्य शनकैः नकश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नककिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेका हिमजलैः स्फुरन्ति कामाक्षी स्फुटरुचिमये पल्लवचये तवादत्ते मैत्रीं पतिकसुदृशा पादयुगली नताणां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत्संसार प्रसरगरिमस्तम्बनजपः त्वदीयः कामाक्षी स्मरहरमणो मोहनजपः
पटीयानः पायात् पदनलिनमञ्जीर निनदः वितन्वीतानाते मम शिरसि कामाक्षि कृपया पदाम्बोजन्यासं पशुपरिबृड प्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरम् दृशा नानन्द्यन्ते नलिनभवनारायण मुखाः प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमयधूम प्रचुरिमा प्रदीप्तः पादाब्ज द्युतिवितति पाटल्यलहरी कृशाणुः कामाक्ष्या मम दहतु संसार विपिनम् वलक्ष श्रीरिक्षाधिप शिशुसदृक्षैस्तवनकैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपित भव संक्षोभ गरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तान सुभगान् अनन्ताभिर्बाभिः दिनमणुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्ता मणिरसौ ददानो बास्वत्ताम् अमृतनिलयो लोहित वपुः विनम्राणां सौम्यः गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषी कामाक्षि भजतां तमः केतुर्मातः तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यान् असुलभ प्रदानादीनानान् अमरतरुदौर्भाग्य जननी जगज्जन्मक्षेम क्षयविदिषु कामाक्षि पदयोः दुरीणामीष्टेकः तव बणितुमाहो पुरुषिकां जनोऽयं सन्तप्तः जननि भव चण्डांशुकिरणैः अलब्धैकं शीतं कणमपि परज्ञान पयसः तमो मार्गे पान्तः तव जटिति कामाक्षि शिशिरां पदाम्बोजच्छायां परमशिवजाये मृगयते जयत्यम्बश्रीमन् नखकिरणचीनांशुकमयम् वितानं बिभ्राणे सुरमुकुटसङ्घट्टम शृणे निजारुण्यक्षौमाः तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्य भवने प्रतिमः कामाक्षि स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणमदीन्द्र तनये सुरेन्द्राशाम् आपूरयति यदसौ द्वान्तमखिलं दुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनम् आरोपयति वा
स्मरव्यापारेष्या पिशुननिटिलं कारयति वा द्विरे पाणामध्यासयति सततं वा दिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्य गरिमा विवेकाम्बस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्र स्मरणकलसङ्कर्षण वशात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरणः महासंवित्सस्य प्रकरवरबीजं गिरिसुते ददानो मन्दार स्तबक परिपाटीं न करुचा वहन् दीप्तां शोणाङ्गुली पटल चाम्पेय कलिकाम् अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणः विकासी वासन्तः समय इव ते शर्वदयिते न कांशु प्राचुर्य प्रसृमरमरा लालिदवलः पुरन्मञ्जीरोद्यन् मरकतमः शैव लयुतः भवत्याः कामाक्षी स्फुटचरणपाटल्यकपटः न दशोणाभिज्ञः नगपतितनूजे विजयते दुनानं पङ्कौगं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदददपराधीनम् अनिशं न केन्दुज्योत्स्नाभिः विशदरुचि कामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राय द्रुह्यति अलसगति लीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोजद्वन्द्वं तव तदपि कामाक्षि हृदयम् मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ताशोणिं न चरणकिरणानां तव शिवे समिन्दाना सन्ध्या रुचिः अचलराजन्य तनये असामर्थ्यादेनं परिभवितुमेतत्समरुचा सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्राक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्य शरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पादोजं प्रतिददति कामाक्षि कुतुकं ददानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजादीशश्लाघा विदिषु विदद्भिर्मुकुलतां रजोमिश्रैः पद्मैः नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तः विषमशरवैरि प्रियतमे कवित्वश्रीमिश्री करणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणाम् अन्तःकरणशरणौ मन्दशरणौ
मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयो रेवपदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदम् मृदिं नाशो निम्ना भगवति ददाते सदृशताम् वने पूर्वस्ये च सततमवने किं तु जगतां परस्येतं वेदः स्फुरति हृदि कामाक्षि सुदियां कथं वाचालोपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या तेषोण च विरपि च कामाक्षिचरणः मनीषानैर्मल्यम् कथमिव नृणां मांसलयते चलतृष्णा वीचि परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षि परवान् तितिषु कामाक्षि प्रचुरतरकर्माम्बुदिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिषु च त्वदीयः कामाक्षि स्फुरितचरणाम्बोधमहिमा नभो मा साटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनबलभीसीम्नि चरण प्रदीपे प्राकाश्यं ददति तव निर्दूत तमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विगूर्णन्ती शान्तिं शलभपरिपाटीव भजते विराजन्ती शुक्तिः नखकिरणमुक्तमणिततेः विपत्पातो राशौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्गिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः भवत्या बिन्दाणो भवगिरिकुलं जृम्बिततमो बलद्रोही मातः चरणपुरुहूतो विजयते वसन्तं अपि मनसि नित्यं परिलसत् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् कवीन्द्राणां नाना भणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार
ప్రకటన కళా కౌశల నిధి అదః కుర్వన్నబ్జం సనక భృగు ముఖ్యైర్ మునిజనై నమస్య కామాక్ష్యాః చరణ పరమేష్టి విజయతే భవత్యాః కామాక్షి స్ఫురిత పద పంకేరుహ భువాం పరాగాణాం పూరైః పరిహృత కళంక వ్యతికరైః నతాణామామృష్టే హృదయ ముకురే నిర్మలరుచి ప్రసన్నే నిశేషం ప్రతిఫలతి విశ్వం గిరిసుతే తవ త్రస్తం పాదాత్ కిసలయమరణ్యాంతరమగాత్ పరం రేఖారూపం కమలమముమేవాశ్రితమభూత్ జితానాం కామాక్షి ద్వితయమపి యుక్తం పరిభవే విదేశే వాసో వా శరణగమనం వా నిజరిపోహో గృహీత్వా యాతార్థ్యం నిగమవచసాం దేశిక కృపా కటాక్షార్క జ్యోతిః శమిత మమత బంధ తమసః యతంతే కామాక్షి ప్రతిదివసమంతర్ద్రడయితుం త్వదీయం పాదాబ్జం సుకృత పరిపాకేన సుజనాః జడానాం అప్యంబ స్మరణ సమయే త్వచ్చరణయోః భ్రమన్మంతక్ష్మా గుమగుమిత సింధు ప్రతిబటాః ప్రసన్నాః కామాక్షి ప్రసభమదర స్పందనకరాః భవంతి స్వచ్ఛందం ప్రకృతి పరిపక్కా వణితయః వహన్నప్యశ్రాంతం మధురనినదం హంసకమసౌ తమేవాదః కర్తుం కిమివ యతతే కేళిగమనే భవస్యైవానందం విదదదపి కామాక్షి చరణః భవత్యాస్తద్రోహం భగవతి కిమేవం వితనుతే యదత్యంతం తామ్యతి అలసగతి వార్తాస్వపి శివే తదేతత్ కామాక్షి ప్రకృతి మృదులం తే పదయుగం కిరీటై సంగట్టం కథమివ సురౌగస్య సహతే మునీంద్రాణామాస్తే మనసి చ కథం సూచి నిషితే మనోరంగే మత్కే విబుధ జన సమ్మోద జననీ సరాగవ్యాసంగం సరస మృదు సంచార సుభగా మనోజ్ఞా కామాక్షి ప్రకటయతు లాస్య ప్రకరణం రణన్మంజీరాతే చరణయుగళే నర్తకవదూః పరిష్కుర్వన్మాతః పశుపతి కపర్దం చరణరాట్ పరాచాం హృత్పద్మం పరమబణితీనాం చ మకుటం భవాక్యే పాతోదౌ పరిహరతు కామాక్షి మమత పరాదీనత్వం మే పరిముషిత పాతోజ మహిమా ప్రసూనై సంపర్కాత్ అమరతరుణి కుంతలభవైః అభీష్టానాం దానాత్ అనిశమపి కామాక్షి నమతాం స్వసంగాత్ కంకేళీ ప్రసవజనకత్వేన చ శివే త్రిధా దత్త
ते वार्ताम् सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमणिशम् सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरी शालिकनिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले पाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्दीताः तव पदयुगी पञ्जरपुटे दुणानं कामाक्षि स्मरणलवमात्रेण जडिम ज्वरप्रौढिं गूढ स्थितिनिगमनै कुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः स्तव चरणसिद्धौषधमिदं रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मतिततिमिराभ्यां न करुचा निदेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमदनजनानां परिषदा मनोभृङ्गे मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहरवामाक्षि रमतां शिवे संविद् रूपे शशिशकलचूडप्रियतमे क्षणैर्गत्या गत्या जितसुरवरेभे गिरिसुते यतन्ते संतस्ते चरणनलिनालानयुगले सदा बद्धं चित्त प्रमदकरियोतं दृढतरं यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रतयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रदत्ते कामाक्ष्याः चरणतरुणा नित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परीपाकं दत्ते परिमलवती सूक्तिनलिनी पुरा मारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तु हि न शैलेन्द्र तनये अतस्ते कामाक्षि स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्ज युगलम्
पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतिकरहितानां परिबृडे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलं इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिलजगदाह्लादजनकं सविश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूप कलया इति पादारविन्दशतकं सम्पूर्णम् श्रीगुरुभ्यो नमः।